नमस्ते आचार्य। अस्माकं विद्यालयस्य क्रीडोत्सवे पादकन्दुकक्रीडायां वयं विजयं प्राप्तवन्तः। ओ वर्धापनानि, अभिनन्दनं भवताम्। अपि भवन्तः जानन्ति यत् भवतां प्रतिद्वन्द्विनः कथं पराजिताः? आं जानामि आचार्य। अस्माकं दलस्य क्रीडकेषु परस्परं सम्यक् सामञ्जस्यम् आसीत्, किन्तु विपक्षिदले तद् न आसीत्। सत्यमाचार्य, तस्य दलस्य क्रीडकेषु परस्परं मनोभेदः द्वेषभावः च आसीत्। ते अन्योन्यं सहयोगं न कृतवन्तः। तर्हि वदन्तु, विजयप्राप्त्यर्थं किं किम् आवश्यकम्? मिलित्वा कार्यकरणम्, एकता, परस्परं सामञ्जस्यं च आवश्यकम्। सत्यमेव उक्तम्। एष एव सन्देशः वेदे सङ्गच्छध्वं सम्पदध्वम् इत्येवं प्रदत्तः। आचार्य, कस्मात् वेदात् गृहीतः एष सन्देशः? कः च अस्य अभिप्रायः? प्राचीनभारतीयज्ञानपरम्परायां वेदः साक्षात् ब्रह्ममुखनिसृता पवित्रतमा देवी वाक् इति मन्यते। वेदस्य चत्वारः संविधाः सन्ति: ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः चेति। इमे वेदाः अद्य विश्वस्य प्राचीनतमसाहित्यरूपेण विद्वद्भिः मन्यन्ते। भवन्तः सर्वे स्नात्वा शुद्धवस्त्राणि परिधाय पादत्राणं बहिः स्थापयित्वा अस्यां प्रार्थनासभायां समुपस्थिताः सन्ति। अतः आगच्छन्तु। प्रणामाञ्जलिं कृत्वा नेत्रे मीलयित्वा समवेदस्वरेण च वेदमन्त्राणाम् उच्चारणं कुर्मः। सङ्गच्छध्वं संवदध्वम्।